अथ उत्तमचरित्रम् उत्तमचरित्रस्य रुद्र ऋषिः महासरस्वती अनुष्टुप्छन्दः भीमाशक्तिः भ्रामरीबीजम् सूर्यस्तत्त्वम् सामवेदस्वरूपम् श्रीमहासरस्वतीप्रीत्यर्थम् उत्तमचरित्रजपे विनियोगः श्रीमहासरस्वती ध्यानम् ओण्टाशूलहलानि शङ्खमुसले चक्रन्धनुःसायकम् हस्ताब्जैर्दधती घनान्तविलसच्छीताञ्च तुल्यप्रभाम् गौरीदेहसमुद्भवान् त्रिजगतामाधारभूताम् महापूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम् पञ्चमो ध्यायः देव्यादूतसंवादः ॐ क्लीं रुहृरुवाच पुराशुम्भनिशुम्भाभ्यामसुराभ्यां शचीपतेः त्रैलोक्ययज्ञभागश्च मदबलाश्रयात् तावेव सूर्यतान्तद्वदधिकारम् तथैन्दवम् कौबेरमथयाम्यम् चक्रातेवरुणस्य च तावेवपवनर्द्धिञ्च चक्रतुर्वह्निकर्म च ततो देवाविनिर्धोता भ्रष्टराज्याः पराजिताः हृताधिकारास् त्रिदशास्ताभ्याम् सर्वे निराकृताः महासुराभ्याम् ताम् देवीम् संस्मरन्त्यपराजिताम् तयास्माकम् वरो दत्तो यथापत् भवतान्नाशयिष्यामि परमापदः इति कृत्वा मतिम् देवा हिमवन्त नगेश्वरम् जग्मुस्तत्र ततो देवीम् विष्णुमायाम् प्रतुष्टुवुः